अथ नारायण त्रिंशोपचार पूजा ध्यानम सुरकदंबके प्रश्रयेण वे नियत सेवितां गोकुलोत्सवं किरीटकुण्डलां पीतजाम्बरां खलनिषूदनां कृष्णम् आवहे आवाहनं खगपवाहनं क्षीरजाप्रियं भवभयापहं भुक्तिमुक्तिदां सुरपतिं जगन्नाथमीश्वरं कमलवासमा वाहयाम्यहम् आसनं विधिमुखामरेर्नम्रमूर्तिभिः प्रणतसंश्रितां दुर्धरादिमत् वरमणिप्रभा भासुरं नवां जनपगृह्यतां स्वर्णासनं पाद्यं कुसुमवासितां गन्धविस्तृतां मुनिनिषेवितां सादरेण वे ध्रुवपराशराभीष्टदप्रभो जनपगृह्यतां पाद्यमुत्तमम् अर्घ्यं कनकसम्पुटे स्थापितं वरां जलसुवर्णमोक्ताफलैर्युतां करसरोरुहाभ्यां घृतं मया जनपगृह्यताम् अर्घ्यम् उत्तमम् आचमनीयं तव रमायुज सेवना जना नृपतिसन्निभाः सम्भवन्ति सुरतरङ्गिणी शुद्धवारिभिर्जनपगृह्यताम् आत्मनं शुभं पयस्नानं सुरगवोद्भवां वीर्यवर्धकां निखिलदेहिनां जीवनप्रदं शशधरप्रभां फेन संयुतां जनपगृह्यताम् अर्पितं पयः दधिस्नानं शुचिपयः समुद्भूतमुत्प्रदं व्रजनिवासिभिः स्वादितं शुभं रजतसन्निभां शीततामयां जनपगृह्यताम् अर्पितं दधि घृतस्नानं हुतवः प्रियां क्षीरजोद्भवां सकलदेहिनां सत्त्ववर्धकं कुमुदसदृशां विष्णुदेवतां जनपगृह्यताम् अर्पितं घृतं मधुस्नानं मधुलतोद्भवां स्वादुमञ्जुलां मधुपमक्षिका देर्मिनिर्मितां मधुरतामयां गन्धसम्प्रदां मधुहते अर्पितां गृह्यतां मधु शर्करास्नानं मदनकार्मुकात् यामि निर्मिता मधुरतान्वितां सर्वपापः सरसतां गता तारकोपमा जनपगृह्यतां शुद्धशर्करा अभ्यङ्गस्नानं कदम्बकेतकी पुष्पसम्भवां मृगमदान्वितां यन्त्रनिर्मिताम् अनुपकारिणां भक्तितो मया जनपगृह्यतां तैलम् अर्पितं स्नानं हरिपदाम्बुजा नर्मदामहीं सरयुचन्द्रभागाभ्यायतां जलजवासितां स्नानहेतवे जनपगृह्यताम् अर्पितं जलं वस्त्रं विविधतान्तुभिर्गुफितं नवां सुतपनीयभां सोत्तरीयकं मधुरिपो जगन्नाथमाधव जनपगृह्यतां वस्त्रम् अर्पितं यज्ञोपवीतं त्रिगुणितं सितेरर्कतन्तुभिः कृतमिदं मया शुद्धचेतसा निगमसम्मतं बन्धमोचकं जनपगृह्यताम् उपवीतकं
गन्धं समर्पयामि मलयज सम्भवां पीतवर्णकां मृगमदादिभिर्वासिताम्बरां मुदितषट्पदां कुङ्कुमान्वितां जनपगृह्यतां गन्धम् अर्पितम् अक्षतां कमलसम्भवा मौक्तिकोपमां श्रीपदगोदके क्षालितः शिवः अगरुकुङ्कुमैर्मिश्रिताभरा जनपगृह्यताम् अर्पिताक्षताः पुष्पाणि तरुणमल्लिका कुन्दमालती बकुलपङ्कजा नांसामुच्चये सततसूत्रितां भक्तितो मया जनपगृह्यतां हारम् अर्पितं श्वेतचूर्णं कदम्बकेतके वृक्षसम्भवां विविधसौख्यदां कान्तिवर्धनं शीतकरोपमां स्नेहसत्कृतां जनपगृह्यतां श्वेतचूर्णकं रक्तचूर्णम् अमरजादिभिर्देववृन्दकेः शिरसि विग्रतां प्रश्रयेण वे तपनसदृशां दृष्टिमुत्कलां जनपगृह्यतां रक्तचूर्णकं सिन्दूरम् गणपतिप्रियां बालसूर्यभां पवनसूनुना स्वीकृतं सदा सुरभिवासितां सूक्ष्मचूर्णकां जनपगृह्यतां नागसम्भवं धूपमग्रापयामि अगरुगुकुलाद्यादिमिश्रितां तपनयोगजोद्भूतसौरभम् अमरवृन्दकेः स्नेहसत्कृतां जनपगृह्यतां धूपम् उत्तमं दीपम् अनलतेलिनी गौग्रतान्वितां तिमिरनाशकां दीप्ततन्तुभिः कनकभाजने स्थापितं मया जनपगृह्यतां दीपम् उत्तमं नैवेद्यं पनसदाडिमा भ्रादिसत्फलां सुग्रतमोदका पूपपायसं रजतभाजने स्थापितं मया जनपगृह्यतां खाद्यम् उत्तमम् आचमनीयं जलधिगोद्भवां शीततामयां सकलप्राणिनां प्राणदायकं विधिसमर्पितां शुद्धचेतसा जनपगृह्यताम् आचमनं शुभं ताम्बूलं कपूरसम्भवं भोगचूर्णयो मृगमदेलुकां वासितं वरं फणिलतादलेः कृप्तबीडकं जनपगृह्यताम् हास्यभूषणं दक्षिणां निखिलयाचिनां श्रेष्ठभोगदा निगमसम्मता कर्मपूर्णदा सकलभूजनेः वाञ्छिता सदा जनपगृह्यतां दक्षिणां समर्पयामि नीराजनम् उतवः प्रियैर्मिश्रितं वरां जलधिजैर्युतां सर्वपापहं मुखविलोकनार्थाय सत्कृतं जनपगृह्यताम् आर्तिक्यं शुभं प्रदक्षिणां वरदसञ्चितां पूर्वजन्मभिर्दहति कल्बिषां तत्प्रदक्षिणां नरहरिमुदा शुद्धचेतसा सततम् ईश्वरं तां नमाम्यहं नमस्कारं जय जय प्रभो सात्वतां पते शरणवत्सला भीष्टसाधक यदुपते जगन्नाथ सर्वदा शरणम् आगतं पाहि पाहि माम् इति नारायण तीर्थोपचार पूजा।